स्मरन्ति साधवा नित्य सर्वकार्येषु माधव। ଉଠି ଆଉ। हरि ओम श्री विष्णवे नमः। ସମସ୍ତଙ୍କର ପଢ଼ନ୍ତୁ ଏଇଟା। श्री विष्णवे नमः। पवित्रो पवित्रो वा सर्ववस्ताङ्गतमिमं जास्पृत्पुण्डरीकाख्यं सभयन्तरः शुचिः। ସେ ସମସ୍ତଙ୍କ ବୁଲେଇ। ସାର୍ ରହୁନୁ, ସାର୍ କହିଲେ। भरद्वाजगोत्रः राजनामधेयं च राष्ट्रकमलभ्यं सहस्रधाराय सहस्रमूर्तवे सहस्रशिरसिनाहवे सहस्रनमने दुर्गधारिणे नमो नमः। विगानं महाभागं विनाशकारकं प्रभु नमस्ते प्रदवानं। छाड, छाड, छाड। धर्मलोकस्यैव गृहाणं परमेश्वराय मया निवेदितं भवत्यां कल्याणहेतवे सर्वाष्टकमलभ्यं सहस्रधाराय सत्यश्रयं तत्तं। ଟେକିକି ଦେଖ। नमस्ते प्रदवानं ज्ञानरूपाय च सहस्रं सद्यन्ति श्रेयं दिव्यं चक्षुरावतमसं परिविघ्नमस्तु। सहस्रधारयं सद्यन्ति सूरय दिव्यभ्य चक्षुरावतमसं परिविघ्नमस्तु। ज्ञानरूपाय चक्षुषे सर्वलक्षणाङ्ग सम्पन्नाङ्ग पुरुण्याहं पुरुण्याङ्ग वस्तु विज्ञापनमस्तु ब्राह्मणं ଠିକ୍ ଅଛି, ଅଗସ୍ତି। रागानाग्यप्रदानं करमाणं मे शुभाङ्ग भवन्तो शुभानि भवन्तो। संसार दावा नललीललोके त्राणाय कारुण्य घन घनतम् प्राप्तस्य कल्याण गुणानवस्य। ॐ मन्त्रस्य शरीरात्मा ऋषि प्रकृति छन्द ब्रह्ममय देवता भूमि पूजने विनियोग। ॐ भूरस्य भूमिरस्य द्वितीयस्य विश्वधाया धरित्री पृथ्व्यादिग्र कलश स्थापयतं विश्वन्ति हव पुनरुद्वा निवतस्व न सहस्र। ଟେକିକି ଦେଲେ କ'ଣ ସାର୍? वय सती पुनर्वा विषवाग्रही वरुणस्य स्तम्भनमसि वरुणस्य स्तम्भ सजन्यस्तः वरुणाय नमः। वरुण भावाहयामि वरुणत्रागच्छ। धूप ଦିଟା ଦିଅ। वनस्पतिरुथदितं गन्धाढ्यं सुमनहरम् आग्रेणं सर्वदेवानं धूपयो नमामि देव स्वाहा। पुनर्गर्भस्त्वशोभने नमामि देव चरणारविन्दम्। ॐ धूप इति मन्त्रस्य शरीरात्मा ऋषि धूपदानार्थे प्रत्याचमन्यं सुधा प्रतिसद्यसुराय। ॐ ज्ञानावनस्पतिरसभूतं गन्धाढ्यं सुमनोहरम् आग्रेणं सर्वदेवानं धूपयं विनाशिने नमस्ते प्रदवानं सन्तमगुणाय ଛିଡ଼ା ହେଇଥିବ। लोकस्त्रीराय मया निवेदितं भवत्या मम कल्याण हेतवे। ॐ वनस्पतिरसभूतं गन्धाढ्यं सुमनोहरम् आग्रेणं सर्वदेवानं धूपयवतीं सद्यन्ति सुराय त्वं चरणारविन्दं समर्पयामि। गणपत्यादि पञ्चदेवताभ्यो आसनं नमः। गणपत्यादि पञ्चदेवताभ्यो पादासनं नमः। पाद्यं नमः। हरिगदत्यं स्वाहा। गन्धये नमः। दीपधूपार्थे माल्य पुष्पाञ्जलि भूषण। ॐ ମଝିଟା, ହଁ, ସେଇଟା, ସେଇଟା। नामसि अन्धकार निवारकं ଆଉ ଟିକେ ଉପରକୁ मया ଉପରକୁ। ନିବେଦିतं ଭବତି ସେଇଟା, ମମ କଲ୍ୟାଣ ହେତବେ। ॐ ଦୀପଧାରାୟ ନମଃ। ଦୀପଧାରାୟ ତ୍ୱं ଚରଣାରବିନ୍ଦ ଯୁଗଳେ ସମର୍ପୟାମି। ବେ ପଣ୍ଡା। आयुर्देहि यशोदेहि श्रियोदेहि त्वमेव चाह पुत्रमनसः देहि मे अधिकारकाः मगवकत्याः जस्य लोमिनि स्थिताः मेघा सिन्धुसागरनिमग्नाः मुखैश्चो सागर समुद्राश्च तोरा तस्मै त्वयात्मने नमः। सूर्य सोमागर गाय जीव शुक्र किरहवः केतुरेते प्रयच्छन्तो ममायुर्बलमूर्तमम्। इन्द्राग्नि जमनयोध्याः वरुणरेण। शङ्कर पद्मध्वनिस्थानन्त वाङ्पान्तो सर्वदा। स्थानेस्तुरी नमस्तुभ्यं रूपसख्या प्रदायिनी स्थानकामप्रदे देवी सदा मङ्गलकारिणी। ग्रामदेवताभ्यो नमः। ग्रामदेवताभ्यो आसन पदासन ग्रामदेवताभ्यो घटस्तां स्तं स्थिरो भवः, घटस्तां स्तं स्थिरो भवः, घटस्तां स्तं स्थिरो भवः। ब्राह्मूलमन्त्रेण एतानि पठेत विद्वा सङ्कल्पमाचरयते विधि। नम सहस्रे सद्यन्ति सुरय देवीभ्यो ज्ञानास्तं पङ्कजाके अद्य सहस्रधाराय विष्णुर्विष्णु शुक्लाम्बरं धरं विष्णुं शशिवरणं चतुर्भुज प्रसन्न वदनं ध्याये सर्वविघ्न प्रसन्ने स्मृते सकल कल्याण भाजनं यत्र जायते पुरुष तमदं नित्यामि व्रजामि शरणं। हरि शङ्ख चक्र गदा पाणि द्वारिकान्याच्युत्य गोविन्द पुण्डरीकाख्यं रक्षणं शरणागतः अद्य पुण्यः विशातद्यन्तं श्रेयं दिव्यं माघ मास अद्य वासरे भौम्य वासरे अद्य सङ्क्रान्ति अद्य सहस्रे सद्य श्रेय मकर सङ्क्रान्ति महासप्ताब्दे सिद्ध्य सूर्याय नमस्ते। प्रियदेवानं ज्ञानरूपाय चक्षुषे। गोत्र जे अद्य गोत्र जे भरद्वाज गोत्र राजा नामधेय सपत्नी छन्दाराणि नामधेय सद्य सूर्याय तप्त काञ्चन वर्णाभ्य नमस्ते। परिवारस्य मङ्गलकामनार्थे श्री सद्गुरु साईनाथ महापुरुषचरणारविन्दे अद्य सङ्क्रान्ति होमस्य सङ्कल्पितार्थे सर्वदेवानां होम करिष्यो ग्रामदेवतां ଦିବାକର। होम करिष्यो। अद्य अनुष्ठान उन्नति मार्गार्थे अद्य सहस्र पूजा कर्मार्थे क्रियते तार बार नक्षत्र ग्रह जोग लग्न मुहूर्त कांस केशु गुण विधि विशेषण धर्म अर्थ काम मोक्ष चतुर्वर्ग फल प्राप्त्यर्थे आदि भौतिक आदि जन्मित ଦିବାକର। ଦିବାକର। ବର୍ତ୍ତମାନେ କଳି ଦିବାକର। ଭାରତ ବର୍ଷେ ତାକୁ କହୁଛ। ତାକୁ କହୁଛ। ତାକୁ କହୁଛ। ନଦୀର ଉତ୍ତର ତୀରେ, ବୈତରଣୀ ନଦୀର ଦକ୍ଷିଣ ତୀରେ ବେଦ ବ୍ରାହ୍ମଣ ସନ୍ନିଧେ ଅଶୁଭ ଫଳ କ୍ଷୟାର୍ଥେ ଶୁଭ ଫଳ ସ୍ଥିତ୍ୟାର୍ଥେ ଅଦ୍ୟ ସହସ୍ର ରାଶିନାଂ ଶନି ରାହୁ କେତୁ ଏବଂ ଏକାଦଶା ଫଳଦା ସନ୍ତୁଷ୍ଟ ଭବନ୍ତୁ, ଅସ୍ମାକଂ ବରଦା ଭବନ୍ତୁ। ତସ୍ୟତ୍ରାଣି ପ୍ରୟତ୍ନମେ ସଂକଳ୍ପାର୍ଥ ବିଦ୍ୟ ସୂର୍ୟଂ ନମାମି ଦେବସ୍ତ୍ୱହା ପୁନର୍ଗର୍ଭସ୍ଥଂ ଦ୍ୱିତୀୟ ଅଦ୍ୟ ଜଳପୁରୟଂ ହିରଣ୍ୟ ଗର୍ଭ समवताग्निपुत्रस्य जात सतिरेक आसी सदाधारं विभूताङ्ग विषाभिदेमरज्यागतं द्रङ्गमं ज्योतिषं ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। एकादशा फलदा भवन्तु, तस्य स्वामी प्रयसमे। ॐ अग्निपञ्चाक्षरमन्त्रस्य कौसुविरूपाख्य ऋषि अग्निदेवता अङ्गबीज मङ्गशकति दधिश्च घृतकलरप्रवणाग्निरचने विनियोग। ॐ अङ्गुष्ठाभ्यो नमः। परनन्दतनयं स्वाहा। शिखाय पूजा कवचाय नेत्रभ्यं नमस्ते। गदवानं सहस्रधाराय सत्यं त्रिशूलय दिव्यं चक्षुरावतं समपरिविघ्नमस्तु। सहस्रधाराय सहस्रमुत्तमे सहस्रशिरसि बाहवे सहस्रनमने जुगधारे नमो नमः। सहस्रे सत्यं त्रिशूलयं दिव्यं चक्षुरावतं समपरिविघ्नमस्तु। नमामि देवस्त्वहा पुनर्गर्भस्त्व द्वितीय वसन्तुनेन नमस्ते। भगवानं ज्ञानरूपाय चक्षुषे। सहस्रं सत्यं त्रिश्रेयं दिव्यं चक्षुरावतं सं अग्निपञ्चाक्षरमन्त्रस्य कौसुविरूपाख्य ऋषि अग्निदेवता। ॐ वैष्णवाग्नये नमः। वैष्णवाग्नये सत्यं त्रिश्रेय ଦିବାକର। दिव्यं चक्षुरावतं समपरिविघ्नमस्तु। ज्ञानरूपाय पुण्यं पुण्यं विज्ञान वचनं गोब्राह्मणभ्यो राज्यपदानं कर्म आरम्भे शुभं भवन्तु। ॐ एष गर्भः गर्भधात प्रदूष्यमाणः सर्वतः मुखः। ॐ घृता सत्यन्ति श्रेय सविदं दद्यात्। नमस्ते प्रजवानं सत्यस्नाय। नरकान्नवतारणाय वासाय विद्यन्ति श्रेयं परिविघ्नमस्तु। नमस्ते तद्वानं सहस्रधारय सहस्रमुखमे सहस्रशिरसि बाहवे। ଚୁନେଇ ଦିଅ ପୁରା ଝିଅ। ପୁରା ଛୋଟ ଛୋଟ କରିଦେ, ମୁଣ୍ଡ ଭଳିଆ। ଚୁନେଇ ଦିଅନ୍ତି ଅଧ ଅଧ। ହାତରେ ଦିଅ। ସମସ୍ତଙ୍କର ଦେଖେଇ ସାରିଲିଣି। ସବୁ ବାରମ୍ବାର ଏ 4-5 ଥର ନେଲିଣି। 10 ଥର ନେଇ ଏକରୁ ଆସି ଠାକୁରଙ୍କୁ ନେଇ ଏ ବଡ଼ ଭାଇମାନେ ଭିତରେ ଅଛନ୍ତି, ତାଙ୍କର ନେଇ। କହିଛନ୍ତି ଆପଣ। କହିଛନ୍ତି ମାଉସୀ ଧରିବି ଛିଡ଼ା ଅଛି। ଆରେ ଚାକିରି ଗୋଟେ ତାଙ୍କୁ ସେ ମୋବାଇଲ। ଦେଖିଛ ଭାଇମାନେ, ଏଇଠି ବସିଛନ୍ତି ବା କି ଲୋଲା। ଚାରିଆଡ଼େ ବୁଲେଇକି ଧରିବ, ବୁଲିବ ଚାରିଆଡ଼େ। ସେ ଗୋଟେ ଜାଗା ଠିଆ ହେବେ। ପୁରା ଗୁଣ୍ଡ ଆକାରରେ ଚାକିରି ମିଶି। ମୁଁ ପଡ଼େ। ସେଗୁଡ଼ାକ ଚାଲିଛି ଇଏ। ଆରେ ଭାଇ ତମ ଉଠା, ଯେମିତି ହଉଛ ଏଇଟା କଣ ପେପର ଫେପର ବାହାରି। ନା। ତଥାପି ରଖିଛି ମୁଁ ନିଜେ। ॐ भू इति मन्त्रस्य भुव इदं भुव स्वाहा, इदं भुव, इदं भुव स्वाहा। ॐ प्रजापतये स्वाहा, इदं प्रजापतये। ॐ गं गणानाथं गणपतिं भवामहे सुगिरिनाथं गणपतिं भवामहे वस्तु स्वाहा। इदं गणपते वरुणस्य स्तम्भनमस्य वरुणस्य स्तम्भसदनस्य वरुणाय स्वाहा, इदं वरुणाय। ओमाकृष्णेन सवर्तमान निवेदनमत्तजेन शब्दार्थगमनादित्यादि नवग्रहेभ्यो स्वाहा, इदं आदित्यादि नवग्रहेभ्यो। ॐ प्रातारविन्द्रं विकारविन्द्रं भवामिन्द्रं स्वाहा, इदं इन्द्राय बालभ्यो। ॐ नमस्ते भगवान् सत्यं ज्ञानताय स्वाहा, इदं देवताभ्यो। ॐ तदा विष्णु परम सदा वसन्ति सुरया दिव्य पुरातन विष्णुवे नारायणाय स्वाहा, इदं नारायणाय। ॐ श्री सदलक्ष्मी समुद्राराध्य परिसर जातं ॐ सत्यं तिष्ठेन सिद्ध्यं चतुरारं वरेण्यो सुनमस्ते भगवानं सन्तमतमं लोकस्यैव गृहाय परमेश्वराय स्वाहा, इदं त्र्यम्बकाय। ॐ त्र्यम्बकं विरामहे सुगन्धि पुष्टिवर्धनं रूपारूपाभिभवनादं स्वाहा, इदं महेश्वराय। ॐ त्र्यम्बकं दामहे सुगन्धि पुष्टिवर्धनं रूपारूपमिव बन्धनात् स्वाहा, इदं आखण्डेश्वराय। ॐ त्र्यम्बकाय महारुद्राय स्वाहा, इदं गोपालेश्वराय। ॐ त्र्यम्बकाय महारुद्राय स्वाहा, इदं महाविनायकेश्वराय। ॐ त्र्यम्बकाय महारुद्राय स्वाहा, इदं चन्दनेश्वराय। ॐ त्र्यम्बकाय महारुद्राय स्वाहा, इदं वासुकेश्वराय। ॐ त्र्यम्बकाय स्वाहा, इदं महारुद्रकौलासेश्वराय। ॐ त्र्यम्बकाय महारुद्राय स्वाहा, इदं सपनेश्वराय। ॐ त्र्यम्बकाय महारुद्राय स्वाहा, इदं काशी विश्वनाथेश्वराय। ॐ त्र्यम्बकाय महारुद्राय स्वाहा, इदं नमकेश्वराय। त्र्यम्बकाय महारुद्राय स्वाहा, इदं लिंगराजेश्वराय। त्र्यम्बकाय महासुराय गुप्तेश्वराय स्वाहा, इदं गुप्तेश्वराय। ॐ त्र्यम्बकाय महारुद्राय स्वाहा, इदं श्री सर्वेश्वराय। त्र्यम्बकाय महारुद्राय स्वाहा, इदं कर्कटेश्वराय। त्रयम्बकाय महारुद्राय स्वाहा। इदं ईशानेश्वराय। ॐ त्रयम्बकाय महारुद्राय स्वाहा। इदं केदारेश्वराय। त्रयम्बकाय महारुद्राय स्वाहा। इदं कपिलेश्वराय। ॐ त्रयम्बकाय महारुद्राय स्वाहा। इदं विश्वेश्वराय भगेश्वराय स्वाहा। इदं भगेश्वराय। ॐ तिष्ठं चिकित्सवेशी भयमे समुपस्थित यदि सख्यम असख्यम दुर्गे भगवत्सना विरजा दिव्ये स्वाहा। ॐ तिष्ठं चिकित्सवेशी भयमे समुपस्थित यदि सख्यम असख्यम दुर्गे भगवत्सना विरजा दिव्ये स्वाहा। विरजा दिव्ये। ॐ तिष्ठं चिकित्सवेशी भयमे समुपस्थित यदि सख्यम असख्यम दुर्गे भगवत्सनाय वनदुर्गाय स्वाहा। वनदुर्गाय। ॐ तिष्ठं चिकित्सवेशी भयमे समुपस्थित यदि सख्यम माता मंगला समुद्रपदवीचा मंगला दिव्ये नमो नमः। मंगला दिव्ये स्वाहा। इदं मंगला दिव्ये श्रीक्षेत्रवासिनि सहस्रशतं विश्वजगद्विज्ञान शङ्खपित्राय स्वाहा। शङ्खपित्राय अभ्य सहस्रधाराय स्वाहा। इदं सहस्रधाराय विश्वेश्वराय नमस्ते। अद्य रविमहाराय स्वाहा। रविमहाराय चन्द्रमहाराय स्वाहा। चन्द्रमहाराय मङ्गलमहाराय स्वाहा। मङ्गलमहाराय बुधमहाराय स्वाहा। बुधमहाराय ॐ बृहस्पतिमहाराय स्वाहा। शुक्रमहाराय स्वाहा। शुक्रमहाराय ॐ शनिश्चरमहाराय स्वाहा। राहुमहाराय स्वाहा। राहुमहाराय केतुमहाराय स्वाहा। केतुमहाराय नमः। ॐ नमस्ते प्रणवाय नमः। ॐ गुरुनाथपि परापत सुकन्नापनावतं स्वाहा। इदं गुरुने। ॐ गुरुनाथपि परापत सुकन्नापनावतं स्वाहा। मन्त्रहीन क्रियाहीन भक्तिहीन मोहि কি ধন দেই তো শিবে ধন মোর নাই। সমুদ্রে গৃহ তব গৃহিণী কমলা কি ধন দেই তো শিবে আহে ଚକାଡୋଳା। ଜୀବ ହୋଇଥିଲେ ଯନ୍ତ୍ର ତୁମ୍ଭେ ଅଟ ଯନ୍ତ୍ରୀ। ଯନ୍ତ୍ରୀ ବିନା ଯନ୍ତ୍ର କେବେ ବାଜି ନ ପାରନ୍ତି। ଏତିକି ଗୁହାରି ମୋର ଏ ଅଙ୍କ ଜାୟନ। ଏତିକି ମଳି ଭକ୍ତିରେ ଗ୍ରହଣ କର ଭକ୍ତି ପୁଷ୍ପାଞ୍ଜଳି। ଭକ୍ତି ପୁଷ୍ପାଞ୍ଜଳି। ଆସମ ହୃଦୟ ଚାନ୍ଦ ପ୍ରଭୁ ବନମାଳୀ ତୁମ ଭୟ ପାଦ ପଦ୍ମରେ ଏତିକି ମଳି ଭକ୍ତିରେ ଗ୍ରହଣ କର ଭକ୍ତି ପୁଷ୍ପାଞ୍ଜଳି। ମନ୍ତ୍ରହୀनं କ୍ରିୟାହୀनं ଭକ୍ତିହୀनं ସୁରେଶ୍ୱର ଯତ୍ପୂଜିतं ମୟା ଦେବଂ ପରିପୂର୍ଣ୍ଣं ତଦାସ୍ତୁ ମେ। ନମସ୍କାରମିମं ଦେବ ଗୃହାଣं ପରମେଶ୍ୱରः ମୟା ନିବେଦିतं ଭବତି ମମ କଲ୍ୟାଣ ହେତବେ। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ज्ञानरूपाय चक्षुषे नमस्ते भगवानं सहस्रधाराय। ଏଇ କଣ ଖେଳ ଚାଲିଛି କି? ଅନ୍ୟ। ଏଇ ବସ, ହଁ, ହାତ ଯୋଡ଼ିକି ଚାଉଳ ପଡୁ। ଛୁଆ ମୁଣ୍ଡିଆ ମାର।